हरेः ॐ श्री गुरुभ्यो नमः। श्री परमगुरुभ्यो नमः। श्री परात्परगुरुभ्यो नमः। श्री परमेष्ठे गुरुभ्यो नमः। श्री सोशाखा गुरुभ्यो नमः। श्री काण्वशाखा गुरुभ्यो नमः। सर्वेभ्यो गुरुवर्गेभ्यो नमो नमः। वन्देऽहं मङ्गलात्मानं भासदुवं वेदविग्रहं याज्ञवैक्यं मुनिश्रेष्ठं कृष्ण। हरेः ॐ श्री गुरुभ्यो नमः। श्री परमगुरुभ्यो नमः। श्री परात्परगुरुभ्यो नमः। श्री परमेष्ठे गुरुभ्यो नमः। श्री सोशाखा गुरुभ्यो नमः। श्री काण्वशाखा गुरुभ्यो नमः। सर्वेभ्यो गुरुवर्गेभ्यो नमो नमः। वन्देऽहं मङ्गलात्मानं भासदुवं वेदविग्रहं याज्ञवैक्यं मुनिश्रेष्ठं कृष्ण। हरेः ॐ श्री गुरुभ्यो नमः। श्री परमगुरुभ्यो नमः। श्री परात्परगुरुभ्यो नमः। श्री परमेष्ठे गुरुभ्यो नमः। श्री सोशाखा गुरुभ्यो नमः। श्री काण्वशाखा गुरुभ्यो नमः। सर्वेभ्यो गुरुवर्गेभ्यो नमो नमः। वन्देऽहं मङ्गलात्मानं भासदुवं वेदविग्रहं याज्ञवैक्यं मुनिश्रेष्ठं कृष्ण। हरेः ॐ श्री गुरुभ्यो नमः। श्री परमगुरुभ्यो नमः। श्री परात्परगुरुभ्यो नमः। श्री परमेष्ठे गुरुभ्यो नमः। श्री सोशाखा गुरुभ्यो नमः। श्री काण्वशाखा गुरुभ्यो नमः। सर्वेभ्यो गुरुवर्गेभ्यो नमो नमः। वन्देऽहं मङ्गलात्मानं भासदुवं वेदविग्रहं याज्ञवैक्यं।